ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सर्वमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 फट स्वाहा। ॐ छं छीं छं छं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां शाकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट स्वाहा।
ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सर्वमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः स्वर्गमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ छं छीं छं छौं छः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सर्वमृत्युपाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववद्ग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वभस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 हुं फट् स्वाहा ॐ
विरूपाक्ष दह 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 ॐ फट् स्वाहा ॐ छं छीं छं छं छः ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय विरूपाक्षय दह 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 ॐ फट् स्वाहा ॐ छं छीं छं छं छः ॐ रां ह्रीं ह्रूं ह्रैं ह्रौं रः स्वर्गमृत्यु पाताल त्रिभुवन सचरित देवग्रहाणां दानवग्रहाणां ब्रह्मराक्षसग्रहाणां सर्ववतग्रहाणां सर्ववेतालग्रहाणां साकिनीग्रहाणां डाकिनीग्रहाणां सर्वभूतग्रहाणां कामिनीग्रहाणां सर्वपिण्डग्रहाणां सर्वदेशग्रहाणां सर्वपस्मारग्रहाणां हन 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 भक्षय भक्षय